पुरुषाय नमः। श्री पुराण पुरुषोत्तमाय नमः। श्री पुराण पुरुषोत्तमाय नमः। श्री महादेवाय नमः। श्री महादेवाय नमः। श्री कृष्ण गोविंद हरे मुरारे। श्री कृष्ण गोविंद हरे मुरारे। हे नाथ नारायण वासुदेव। हे नाथ नारायण वासुदेव। जिहवे पिबश्वामृतमेतदेव। गोविंद दामोदर माधवेति। गोविंद दामोदर माधवेति। जन्माद्यस्य यतोऽन्वयादितरतः चार्थेष्वभिज्ञः स्वराट्। तेने ब्रह्म हृदाययादिकवये मुह्यन्ति यत् सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकम्। सत्यं परं धीमहि। धर्मः प्रोज्झित कैतवोत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदम्। तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषभिस्तत् षडात् निगम कल्पतरोर्गलितं फलम् सुखमुखादमृत द्रव संयुतम् पिबत भागवतं रसमालयम् गुरुः रसिका भूयि भावुका नैमिषे निमिषच्छेत्रे ऋषयः सौनकादयः सत्रं स्वर्गाय लोकाय सहस्रसममासत। त एकदातुमुनयः प्रातर्हुतहुताग्नयः सत्कृतं सूतमासीनम् वा प्रपच्छुरिदमादरात्। ऋषयः ऊचुः त्वया खलु पुराणानि चेतिहासानि चानघ आख्यातान्यप्यधीतानि धर्मशास्त्राणि यान्युत यानि वेदविदां श्रेष्ठो भगवान् बादरायणः। अन्ये च मुनयः सूत परावरविदो विदुः वेत्थत्वं सौम्य तत् सर्वम् वेत्थ्यत्वं सौम्य तत् सर्वम् तत्त्वतस्तदनुग्रहात् ब्रूयुः स्निग्धस्य शिष्यस्य गुरो गुह्यमप्युत तत्र तत्राञ्जसायुष्मन् भवता यद् विनिश्चितम् पुंसाम्येकान्ततः श्रेयस् तन्नः संसितुमर्हसि प्रायेणाल्पायुषः सभ्य कलावस्मिन् युगे जनाः मन्दासु मन्दमतयो मन्दभाग्या ह्युपद्रुताः। भूरीणि भूरि कर्माणि श्रोतव्यानि विभागसः। अतः साधोत्र यत्सारम् समुद्धृत्य मनीषया ब्रूहिणः श्रद्दधानानां येनात्मा सम्प्रसीदति सूत जानासि भद्रं ते भगवान् सात्वतां पतिः। देवक्यां वसुदेवस्य जातो यस्य चिकीर्षया तन्नः शुश्रूषमाणानाम् अर्हस्याङ्गानुवर्णितम्
यस्यावतारो भूतानां यस्यावतारो भूतानां क्षेमाय च भवाय च क्षेमाय च भवाय च आपन्नः संसृतिं घोराम आपन्नः संसृतिं घोराम यन्नाम विविशो गृणन् यन्नाम विविशो गृणन् ततः सद्यो विमुच्येत ततः सद्यो विमुच्येत यदि विभेति स्वयं भयं यदि विभेति स्वयं भयं यत् पाद संश्रयासूत मुनयः प्रसमायनाः सद्यः पुनन्ति उपस्पृष्टाः सद्यः पुनन्ति उपस्पृष्टाः स्वरधन्यापोनुसेवया स्वरधुन्यापोनुसेवया स्वरधुन्यापोनुसेवया को वा भगवतस्तस्य पुण्यश्लोकेऽड्यकर्मणः शुद्धकामो न शृणुयाद यसः कलिमलापहम् तस्य कर्माण्युदाराणि परिगीतानि सूरिभिः ब्रूहिणः सद्दधानानां लीलया दधतः कलाः अथाख्याहि हरेर्धीमन् नवतारकथासुभाः लीलाभिदधितः स्वैरम् ईश्वरस्यात्ममायया वयं तु न वृत्तिप्याम उत्तमश्लोकविक्रमे यच्छृण्वतां रसज्ञानां स्वादु स्वादु पदे पदे कृतवान् किल वीर्याणि सह रामेण केशवः अतिमर्त्यानि भगवान्।